मंगलम भगवान शंभुर मंगलम पुरशासनः मंगलम सोमसूर्याग्नि लोचनो मम मंगलम यन्मंगलम कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मंगलम मंगलम पार्वते नाथो मंगलम जन्नवेधरः मंगलम गिरिजादेवे मंगलम सर्वमंगलम गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्म दिवसे तन्मे भवतु मंगलम त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरं भवान्या यत्कृतं भर्तोस् तन्मे भवतु मंगलम ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मंगलम कार्यं तन्मे भवतु मंगलम हारभूषणकेयूरा लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मंगलम यः शिवो नाम रूपाभ्यां या देवी सर्वमंगला तयो संसरणात् पुंसां सर्वतो जय मंगलम मंगलम भगवान शंभुर मंगलम पुरशासनः मंगलम सोमसूर्याग्नि लोचनो मम मंगलम यन्मंगलम कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मंगलम मंगलम पार्वते नाथो मंगलम जन्नवेधरः मंगलम गिरिजादेवे मंगलम सर्वमंगलम गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्म दिवसे तन्मे भवतु मंगलम त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरं भवान्या यत्कृतं भर्तोस् तन्मे भवतु मंगलम ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मंगलम कार्यं तन्मे भवतु मंगलम हारभूषणकेयूरा लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मंगलम यः शिवो नाम रूपाभ्यां या देवी सर्वमंगला तयो संसरणात् पुंसां सर्वतो जय मंगलम मंगलम भगवान शंभुर मंगलम पुरशासनः मंगलम सोमसूर्याग्नि लोचनो मम मंगलम यन्मंगलम कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मंगलम मंगलम पार्वते नाथो मंगलम जन्नवेधरः मंगलम गिरिजादेवे मंगलम सर्वमंगलम गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्म दिवसे तन्मे भवतु मंगलम त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरं भवान्या यत्कृतं भर्तोस् तन्मे भवतु मंगलम ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मंगलम कार्यं तन्मे भवतु मंगलम हारभूषणकेयूरा लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मंगलम यः शिवो नाम रूपाभ्यां या देवी सर्वमंगला
तयो संसरणात् पुंसां सर्वतो जय मङ्गलम् मङ्गलं भगवान् शम्भुर् मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्ने लोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वते नाथो मङ्गलं जह्नवेधरः मङ्गलं गिरिजादेवे मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलं त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरं भवान्या यत्कृतं भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संसरणात् पुंसां सर्वतो जय मङ्गलम् मङ्गलं भगवान् शम्भुर् मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्ने लोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वते नाथो मङ्गलं जह्नवेधरः मङ्गलं गिरिजादेवे मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलं त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरं भवान्या यत्कृतं भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संसरणात् पुंसां सर्वतो जय मङ्गलम् मङ्गलं भगवान् शम्भुर् मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्ने लोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वते नाथो मङ्गलं जह्नवेधरः मङ्गलं गिरिजादेवे मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलं त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरं भवान्या यत्कृतं भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां
या देवी सर्वमङ्गला तयो संसरणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर् मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वते नाथो मङ्गलं जह्नवेधरः मङ्गलं गिरिजादेवे मङ्गलं सर्वमङ्गलम् गिरीन्द्रस्य च मे नायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरं भवान्या यत्कृतं भर्तोस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूरा लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संसरणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर् मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वते नाथो मङ्गलं जह्नवेधरः मङ्गलं गिरिजादेवे मङ्गलं सर्वमङ्गलम् गिरीन्द्रस्य च मे नायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरं भवान्या यत्कृतं भर्तोस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूरा लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संसरणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर् मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वते नाथो मङ्गलं जह्नवेधरः मङ्गलं गिरिजादेवे मङ्गलं सर्वमङ्गलम् गिरीन्द्रस्य च मे नायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरं भवान्या यत्कृतं भर्तोस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूरा लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम्
यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयो संसरणात् पुंसाम् सर्वतो जयमङ्गलम्। मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवीधरः मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम्। गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयो संसरणात् पुंसाम् सर्वतो जयमङ्गलम्। मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवीधरः मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम्। गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयो संसरणात् पुंसाम् सर्वतो जयमङ्गलम्। मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवीधरः मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम्। गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयो सदृशोद्वाहे
तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयो संसरणात् पुंसाम् सर्वतो जय मङ्गलम् मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवीधर मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयो संसरणात् पुंसाम् सर्वतो जय मङ्गलम् मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवीधर मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयो संसरणात् पुंसाम् सर्वतो जय मङ्गलम् मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवीधर मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः
शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयो संसरणात् पुंसाम् सर्वतो जय मङ्गलम् मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवेधर मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयो संसरणात् पुंसाम् सर्वतो जय मङ्गलम् मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवेधर मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयो संसरणात् पुंसाम् सर्वतो जय मङ्गलम् मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवेधर मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम् हारभूषणकेयूर
लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयोः संसरणात् पुंसाम् सर्वतो जय मङ्गलम् मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवीधर मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयोः संसरणात् पुंसाम् सर्वतो जय मङ्गलम् मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवीधर मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयोः संसरणात् पुंसाम् सर्वतो जय मङ्गलम् मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवीधर मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम्
हारभूषणकेयोरा लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयो संसरणात् पुंसाम् सर्वतो जय मङ्गलम् मङ्गलम् भगवान् शम्भुर् मङ्गलम् पुरशासनः मङ्गलम् सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलम् कुमारस्य गिरिजाकल्पयत्पुरा तारकम् जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलम् पार्वते नाथो मङ्गलम् जह्नवीधर मङ्गलम् गिरिजादेवे मङ्गलम् सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास् त्रैलोक्यस्य तपः फले पार्वत्या जन्म दिवसे तन्मे भवतु मङ्गलम् त्रिपुरम् हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतम् भर्तोस् तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतम् मङ्गलम् कार्यम् तन्मे भवतु मङ्गलम् हारभूषणकेयोरा लीलाभुजगभूषयो शिवयो सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयो संसरणात् पुंसाम् सर्वतो जय मङ्गलम्।